हरि ओम। ओम शिवः काशी शिवः काशी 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 शिवः शिवः काशी शिवस्वरूपा हि शिवः काशी मयो मतः नमो वः। अहम आदर्शोऽस्मि अत्रैव वेदविभागस्य प्रथमवर्षीय छात्रोऽस्मि। ओम श्री गुरुभ्यो नमः। विश्वानि देवासा वेतर्दुरितानि परासुवा जद्भद्रन्तन्न आसुवा। ओम वन्दे समस्तजगतां परिपालयित्रीं दात्रीं सदा मधुरमञ्जुलमङ्गलानां पूज्यां दयार्द्रहृदयां परितोषयित्रीं चक्रेश्वरीं भगवतीं शिवशक्तिरूपां। सर्वेभ्यो नमो नमः। मम नाम अभिजितः। अहम् अत्रैव शास्त्री शिक्षाशास्त्री द्वितीये वर्षे पठामि। सृष्ट्याः प्रथमः ग्रन्थः वेदः। आचार्य मनुः लिखति वेदात् सर्वं प्रसिद्ध्यति इति। अर्थात वेदेभ्यः एव सर्वेषां विषयाणां पदार्थानां च प्रसिद्धता इति। आचार्य सायनः ऋग्वेद भाष्य भूमिकायां लिखति अभ्यर्हितत्वात् ऋग्वेदस्य प्राथम्यं तत् योग्यं। सर्वत्र सर्वेषु शास्त्रेषु ऋग्वेदस्य प्राथम्यता विषये उल्लिखितं वर्तते। यथा तस्मात् यज्ञात् सर्वभूतरे चः सामानि जज्ञिरे छन्दागुषि जज्ञिरे तस्मात् यदु तस्मात् दजायत। अत्रापि मन्त्रेऽस्मिन् ऋग्वेदस्य प्राथम्यता दृश्यते, परन्तु आचार्य सायनः सर्वप्रथमं यजुर्वेदस्य भाष्यं चकार। तत्र ननु वेद एव तावन्नास्ति। किमर्थं भोः? कुतः तत् अवान्तरविशेष ऋग्वेदः? तथा हि कोऽयं वेदो नाम न हि तत्र लक्षणं प्रमाणं वास्ति, न च तत् उभयव्यतिरेकेण किञ्चित् वस्तु प्रसिद्धति। न्यायविदां मतं यस्तस्ति लक्षणप्रमाणाभ्यां हि वस्तु सिद्धि इति। अर्थात् वेदस्य न लक्षणमस्ति न प्रमाणमस्ति। वेदात् सर्वं हि निर्बभौ इति वाक्यानुसारं वेदात् एव सर्वेषाम् उत्पत्तिः वर्तते। भवता यदुक्तं तत् सत्यमेव। वेदेभ्यः एव सर्वेषां वस्तूनां पदार्थानां च स्थितिः वर्तते। अतः वेदशब्दे यः वेदधातुः वर्तते सः सत्तात्मिकोऽस्ति। अर्थात् यस्य सत्ता सदा सर्वदा विद्यमानः वर्तते तादृशः अयं वेदः। तत्रापि भवता युक्तं ऋग्वेदस्य व्याख्यानम् आदौ कर्तव्यम् आसीत् यजुर्वेदस्य अनन्तरं, परन्तु आचार्यसायणेन यजुर्वेदस्य प्राथम्यं भवति, परन्तु अर्थज्ञानस्तु यज्ञानुष्ठानार्थतत्वात्तु यजुर्वेदस्य प्रधानत्वात् तद्व्याख्यानम् आदौ एव उक्तं ऋग्वेदस्य एकस्मिन् मन्त्रे। यथा ऋचाहां त्वः पोषमास्ते पपुष्वान् गायत्रन्तो गायते शक्वरेषु ब्रह्मा त्वो वदते जातविद्यां यज्ञस्य मात्रां विमेत उत्वः। भवतः द्वितीयः प्रश्नः आसीत् वेदः एव तावत् नास्ति, तत्तु अनुचितं। मंत्र ब्राह्मणात्मकत्वं तावद् अदुष्टं लक्षणम्। अतएव आपस्तंभो यज्ञ परिभाषायामेव माह मंत्र ब्राह्मणयोर्वेद नामधेयम् इति। साधु साधु। यदि प्रत्यक्ष अनुमान आगमादिषु प्रमाण विशेषेषु अंतिमो वेद इति चेत् न मनवादि स्मृतिषु अतिव्याप्ति दोषः। आगम प्रमाणस्य लक्षणं वर्तते समय बलेन सम्यक् परोक्षानुभव साधनमिति। तस्य लक्षणस्य तासु अपि तद्भावात् इति। यदि अपौरुषेयत्वे सति विशेषणात् अदोषः इति चेत् न। किमर्थं वेदस्यापि परमेश्वर निर्मितत्वेन पौरुषेयत्वात्? यदि शरीरधारी पुरुष निर्मितत्वाभावात् अपौरुषेयत्वम् इति चेत् न। किमर्थं? ऋग्वेदस्य दशममण्डलस्य मन्त्रः सहस्रशीर्षा पुरुषः इत्यादिभिः ईश्वरस्यापि शरीरत्वात्। यदि कर्मफलरूप शरीरधारी जीवनिर्मितत्व भावमात्रेण अपौरुषेयत्वम् इति चेत् न। किं भोः?
किमर्थम जीव विशेषैः अग्निवायवादित्यैर्वेदानाम् उत्पादितत्वात् इति। भवता यदुक्तं तत् अनुचितं तर्हि तयोस्तु स्वरूपमुपरिष्टान्नर्स्यते अपौरुषेयवाक्यत्वमेतदमपि यादृशमस्माभिर्विवक्षितं तादृशमुत्तरमुत्तरष्ट स्पष्टी भविष्यति। प्रमाणानि अपि यथोक्त श्रुते स्मृति लोकप्रसिद्धिरूपाणि वेदसद्भावे द्रष्टव्यानि। यथा घटपटादिद्रव्याणां स्वप्रकाशकत्वाभावेपि सूर्यचन्द्रमादीनां स्वप्रकाशकत्वमवृद्धं तथा मनुष्यादीनां स्वस्कन्धारोहा संभवेपि अकुण्ठितशक्तिरितरवस्तु प्रतिपादकत्ववत् स्वप्रतिपादकत्वमप्यस्तु। अतएव संप्रदायविदो अकुण्ठितां शक्तिं वेदस्य दर्शयन्ति। यथा साबरभाष्ये चोदना हि भूतं भवन्तं भविष्यन्तं सूक्ष्मं व्यवहितं विप्रकृष्टमित्येवं जातीयकमर्थं शक्नोति अवगमयितुं तथा सति वेदमूलायाः स्मृतेः तद् उभयमूलाया लोकप्रसिद्धेश्च प्रामाण्यं दुर्वारं। तस्मात् लक्षणप्रमाणसिद्धो वेदो न केनापि चार्वाकादीनां शक्यते इति स्थितम्। उत्तमम्। वेदाख्यः कश्चित् पदार्थः अस्ति एव परन्तु न तु व्याख्यानमर्हति। किमर्थं चेत् अप्रमाणत्वेन अनुपयुक्तत्वात्। न हि वेदः प्रमाणं तत् लक्षणस्य तत्र दुःसम्पादत्वात्। तथा हि सम्यक् अनुभवसाधनं प्रमाणम् इति केचन लक्षणम् आहुः। अपरे तु अनधिगतार्थगन्तिप्रमाणम् इति याचक्षते न च एतत् उभयं वेदे सम्भवति। मन्त्रब्राह्मणात्मको हि वेदः तत्र मन्त्राः केचित् बोधकाः। परन्तु यथा एकस्मिन् मन्त्रे अम्यक्षात् इन्द्ररिष्टिः षण्येव जरभरी तुर्भरीति यादृस्मिन् भ्रायी तपस्या विदतेति। केचन मन्त्राः संशयात्मकाः यथा अधः सिदासीत् उपरि सिदासीत्। चिन्तयतु, यः उपरि भवति सः अधः न भवति, यः अधः भवति स उपरि न भवति। ओषधेत्राय स्वैनम् इति दर्भविषयकः मन्त्रः। अत्र श्वधिते मैनं हिंसिः इति क्षुरविषयः। शृणोति ग्रावाणः इति पाषाणविषयः। एतेषु अचेतनानां दर्भक्षुरपाषाणानां चेतनवत् सम्बोधनं श्रूयते। ततो द्वौ चन्द्रमसौ इति वाक्यवत् विपरीतार्थबोधकत्वात् प्रमाण्यं। यावत् जीवम् अहं मौनी इति वाक्यवत् व्याघातबोधकत्वात् अप्रमाण्यमिति। अस्तु, भवता यदुक्तं केचन मन्त्राणाम् अर्थाः न भवन्ति, केचन संशयात्मकाः भवन्ति चेत् न। अम्यगादिमन्त्राणाम् अर्थो यास्केन निरुक्तग्रन्थेव बोधितः तत् परिचयरहितानां नवदोषोणमन्त्राणां दोषमावहति। अतएव अत्र लौकिकं न्यायम् उदाहरन्ति। नैषस्थाणोरपराधो यदेनम् अन्धो न पश्यति पुरुषापराधः स भवति। अधस्विदासीत् इति मन्त्रश्च न सन्देहप्रबोधनाय प्रवृत्तः। किं तर्हि जगत्कारणस्य परवस्तुनोति गम्भीरत्वं निश्चेतुमेव प्रवृत्तः। तदर्थमेव हि गुरुशास्त्रसम्प्रदायरहितैर्दुर्बोधत्वं। स एव उपरितनेषु को अद्धा वेद इत्यादि मन्त्रेषु स्पष्टीकृतः। स एवाभिप्राय उपरितनेषु को अद्धा वेद इत्यादि मन्त्रेषु स्पष्टीकृतः। ओखध्यादि मन्त्रेषु अपि चेतना एव तत् अभिमानी देवताः तेन तेन नाम्ना सम्बोध्यन्ते। ताश्च भगवता बादरायणेन अभिमानी व्यपदेशस्तु इति सूत्रे सूत्रिताः। रुद्रस्य विषये एकस्यापि रुद्रस्य स्वमहिम्ना सहस्रमूर्तिं स्वीकारान् नास्ति परस्परव्याघातः। अतः अनादिकालात् वेदस्य अस्तित्वम् आसीत्, अस्ति, भविष्यति। विषयेऽस्मिन् नास्ति शङ्का कलङ्कावकाशः इति उक्त्वा अत्र सिद्धं भवति वेदस्य तथा मन्त्रस्य प्रामाण्यम् अस्ति एव। साधु साधु, धन्यवादः। धन्यवादः। साधु उभौ अपि अभिनन्दनीयौ। बहु उत्तम प्रस्तुतिः अस्ति। तत्र अहमेव एकं लघु प्रश्नं पृच्छामि। वेदः अपौरुषेयः खलु, पुनः प्रामाण्यविषये भवद्भिः अत्र चर्चा प्रस्तुता। किं नाम प्रामाण्यं? प्रामाण्यस्य परिभाषा? प्रमा करोति इति प्रमाणम्।
प्रमां करोति इति प्रमाण प्रमाणम् अस्य वेदस्य प्रामाण्यं कीदृशं स्वतः परतो वा स्वतः स्वतः वेद एव। तु साक्षात् एव मूलः अपि च वेदशब्दस्य मूलधातु वर्तते विद् ज्ञाने इति धातु तस्य अर्थं वक्तुं शक्नुवन्ति किं कति अर्थाः वेदधातोः चत्वारः चत्वारः अर्थाः। वेरि गुड् साधु